श्री नरसिंह कवच स्तोत्रम्। नरसिंह कवचम् वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसंपत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नरसिंहं देवेशं हेमसिंहासनस्थितं विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिंगितवामांगं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलांगं स्वर्णकुंडलशोभितं श्रिया सुशोभितो रसकं रत्नकेयूरमुद्रितं तप्तकांचन संकाशं पीतनिर्मलवाससं इंद्रादीसुरमौलिष्ठा स्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शंखचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानं मुदान्वितं स्वहरत्कमलसंवासं कृत्वा तूकवचं पठेत् नरसिंहो मे शिरः पातु लोकरक्षात्मसंभवः सर्वगोपी स्तंभवासा फालं मे रक्षतु ध्वनिं नरसिंहो मे दृशः पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नरहरि मुनिवर्या स्तुतिप्रियः नासां मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्यादिपः पातु नरसिंहो रसनां मम वक्त्रं पातु बिन्दुवदनः सदा प्रह्लादवन्दितः नरसिंह पातु मे कंठं स्कन्दौ भूभरणान्तकृत् दिव्यास्त्रशोभितभुजो नरसिंह पातु मे भुजौ करौ मे देववरदो नरसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्षा वक्षा कुक्षिविदारणः नाभिं मे पातु नरहरि स्वनाभी ब्रह्म संस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्याणां मन्त्राणां गुह्यरूपदृक् ऊरू मनोभावः पातु जानुनी नररूपदृक् जंगे पातु धराभारा हर्ता यौ सौर्णकेसरी सुरराज्यप्रदः पातु पादौ मे नरहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनुम् महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुदक्षिणेतु महाज्वालस्तु नैरतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतो मुखः नरसिंहः पातु वायव्यां सौम्यां भीषण विग्रहः ईशान्यां पातु भद्रो मे सर्वमंगलदायकः संसारभयदः पातु मृत्योर्मृत्युर्न केसरी इदं नरसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठे नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्ष दिव्यानां ग्रहाणां विनिवारणम् वृश्चिको रगसंभूता विषापहरणं परम् ब्रह्मराक्षस यक्षाणां दूरोत्सारणकारणम् भूर्जे वातालपत्रे वा कवचं लिखितं शुभम् करमूले धृतं येना सिद्धेयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वं मेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा या पठे नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति द्वात्रिंशतिसहस्राणि पट्टे चुद्धात्मभिर्निर्भिः कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेण कृत्वा भस्माभिमन्त्रणम् तिलकं बिभ्रियाद्यस्तु तस्य ग्रहभयं हरेत् त्रिवारं जपमानस्तु दत्तं वार्याभिमन्त्र्य च प्राशयेद्यं नरं मन्त्रं नरसिंहध्यानमाचरेत् तस्य रोगाः प्रणश्यन्ति ये च सुकुक्षिसंभवाः किमत्र बहुनोक्तेन नरसिंहसदृशो भवेत् मनसा चिन्तितं यत्तु सतच्चाप्नोत्यसंशयम् गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हरन्तं दीपयन्तं तापयन्तं दिवि भुवि दिजितं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं घूर्णयन्तं करनिकरशतैः दिव्यसिंहं नमामि
इति श्री ब्रह्मांड पुराणे प्रह्लादोक्तं श्री नरसिंह कवचं संपूर्णम्। हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे रामा राम राम हरे हरे।